अथ प्रथमोऽध्यायः विनियोगः ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकालीदेवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिकाबीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपं श्रीमहाकालीप्रीत्यर्थे प्रथमचरित्रजपे विनियोगः ॐ खड्गं चक्रगदेशु चापपरिघन् शूलं भुषुण्डिं शिरः शङ्खं संदधतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्यपाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच ॐ सावर्णिः सूर्यतनयो युमनुः कथ्यतिष्टमः निशामयतदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः शवभूवमहाभागः सावर्णिस्तनयो रवेः स्वारोचीशेन्तरे पूर्वं चैत्रवंशमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्रा निवौरसान् बभूबूशत्रवो भूपा कोलाविध्वंसिनस्तदा तस्य तैरभवदियुद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिविर्जितः ततः श्वपूरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदाः प्रबलारिविः अमात्यैर्बलिभिर्दुष्टेर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यशभूपति एकाकी जगाम गहनम वनं शतत्राश्रममद्राक्षिद्ध द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकिर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन्मुनिवराश्रमे शोचिन्तयत्तदा तत्र ममत्वा कृष्टचेतनः मत्पूर्वै पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसृ सद्भृत्यैर्धर्मतः भृत, पाल्यते न वा न जाने सप्रधानो मे शूरहस्ति सदा मदः मम वैरिवसं कान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजने अनुवृत्तिं ध्रुवं त्यद्य कुर्वन्त्यन्यमहीभृताम् असम्यव्ययशीलैस्ते कुर्वद्भिः सततं व्ययं संचितः श्रुतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं पार्थिवः तत्र विप्राश्रमाभ्यासे वैशमेकं ददर्शसः सपृष्टस्तेन हेतुश्च गमनेत्रकः शशोक इव कस्मात् दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपते प्रणयोदितं प्रत्युवाचशतं वैश्य प्रस्रयावनतो नृपं वैश्य उवाच मुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादशाधुभिः विहीनश्च धनिर्दारै पुत्रैरादाय मे धनं वनमव्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न विद्मि पुत्राणां कुशला कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्रसंस्थितः किं नु तेषां गृहेक्षेम मक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ता किं नु मेषुतः राजोवाच ये यैर्निरस्तो भवाल्लुब्धे पुत्रदारादिविर्धने तेषु किं भवतस्नेह बध्नाति मानसं वैश्य उवाच एवमे तद्यथाप्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैषं त्यज्यपि तृष्णेऽहं धनलुब्धेर्निराकृतः पतिष्वजनहार्दं च हार्दितेष्वेव मे मनः किमे तन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्नमनस्तेष्वप्रीतिसुनिष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नामवैशोशौ शचःपार्थिवसत्तमः कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चिश्च चक्रतुर्वैश्यपार्थिवौ राजौवाच भगवंस्त्वामहं प्रष्टु मिथ्यामेकं वदस्व तत् दुःखाय यन्मि मनसः स्वस्वचित्तायततां विना मम त्वं गतराजस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारिर्भृत्तिस्तथोज्झितः स्वजनेन च संत्यक्तः तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषां विवेकान्धस्य मूढतां ऋषिरोवाच ज्ञानमस्ते समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् प्राणिना केचिद् परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षीमृगादयः ज्ञानं च तन्मनुष्याणाम् यत्तेसाम मृगपक्षिणाम मनुष्याणाम च यत्तेसाम तुल्यमन्यत्तथो भयो हो ज्ञाने पी सति पश्येतान पतांगान कर्ण पिड्यमाना नपिक्षुदा मानुषा मनुजा साभिलाषासुतान् प्रति प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातितः महामायाप्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवतीः सा बलादाकृष्यमोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम् शैशा प्रसन्ना वरदा नृणाम भवति मुक्तये शा विद्या परमा मुक्तिर हेतु भूतासनातनी संसार बन्ध हेतुश्चैव सर्वेश्वरेश्वरी राजोवाच भगवन काहिसा देवी महामायेति यं भवन ब्रवृति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावाच सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि ततो ब्रह्मामिदाम्बर ऋषि वसा नित्यैवसा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर् बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यार्थ देवानां कार्यसिद्ध्यर्थ माविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्ये कारणविकृते आस्थिर्याशेषमभजत् कल्पान्ते भगवन्प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलुद्भूतौ हन्तुं ब्रह्माडमुद्यतौ सनाभीकमले विष्णु स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चुग्रौ प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रांतामेकाग्रहृदयस्थितः बिबोधनार्थाय हरिर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो रतुलां तेजसः प्रभो ब्रह्मोवाच त्वं सहा त्वं हि वसट्कारस्वरात्मिका क्षुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रास्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वम् त्वयि सृज्यते जगत् त्वयि पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ रूपात्वं स्थितिरूपा च पालने तथा समृद्धिरूपान्ते जगतोष्य जगन्मये महामाया महा महामेधा महास्मृतिः महा भवति महादेवी महासुरी प्रकृतीस्त गुणत्रयविभावििनी मोहरात्रिश्च दारुणा त्वं तुम ेस्ती त्वं तुम बुद्धिर्बोधलक्षणा लज्जा तुष्टिस् शांति शांति रे वच खिनी शूलिनी घोरा गिनीचक्रिणी तथा शंखिनी चापिनी बाण भुषुंडी परिघाधा सौम्या सौम्यतरा शा सुंदरी, परा पापरा परमा परमेश्वरी यच्च किञ्चित् क्वचिदस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तु तदा यया त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावसंनीत कस्त्वां स्तुमिहेश्वरः विष्णुशरीरग्रहण महमीशान एव च कारितास्ते यतोतस्त्वां कष्ट तुं शक्तिमान् भवेत् सात्त्वमित्थं प्रभावे स्वे हृदारेर्देवि संस्तुतां मुहयैतौ दुराधर्षा वसूरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामश्य हन्तुमेतौ महासुरौ ऋषिवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्राश्च नासिका बाहू हृदयेभ्यस्तथोरसः निर्गम्यदर्शनेतस्तौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकारणवेहि शयना ततः सदादृशे च तौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्तेक्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय तस्ताभ्यां युयुधे भगवन्हरे पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः महामाया विमोहितौ उक्तवन्तौ वरुष्मत्तौ ब्रियतामितिके शवं श्रीभगवानुवाच भवेतामध्यमे तुष्टौ मम बद्ध्याबुभावपि किमन्येन वरेणात्र एता बद्धिवृत्तं मम ऋषिरुवाच वञ्चिताभ्यामिति तदां सर्वमापोमयं जगत् विलोक्य ताभ्यां गदितो भगवान् कमलेक्षणः आवां जहीन यत्रोर्वी सलिलेन परिप्लुताम् ऋषिरुवाच तथ्यत्युक्ता भगवतां शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुताश्वयं प्रभावमस्यादेव्यास्तु देव्यास्तु वदामि ते ऐं ॐ तत्सत् श्रीमार्कण्डेयपुराणे सावरणिके मन्वंतरे देवी महात्मे प्रथमः महा।